अग्निः सप्तिम् वाजम्भरम् ददात्यग्निर्वीरम् श्रुत्यम् कर्मनिष्ठा। अग्निरोदसी विचरत्समञ्जन्नग्निर्नारीम् वीरकुक्षिम् पुरम् धिम्। अग्नेरप्नसः समिदस्तु भद्राग्निर्महीरोदसी आविवेश। अग्निरेकम् चोदयत्समत्स्वग्निर्वृत्राणि दयते पुरूणि। अग्निर्हत्यम् जरतः कर्णमावाग्निरभ्यो निरदहज्जरूथम्। अग्निरत्रिम् धर्म। अथो ये अष्टदिक्पानोऽहं नमः। प्रमुञ्च धन्वनस्तु योरार्द्रयोर्जा यास्तदेहस्तैरवः पराता भगवोपा अवदत्यधनुस्वगुण्डहस्राक्षृते ऋडेऋडल्यानां मुखानि गोमस्तमनाभवा यज्जन्नरस्वभक्तिनो विडल्यावानवान। हर हर महादेव महादेव। ॐ नमो भगवते रुद्राय। ॐ नमस्ते रुद्रमन्यव उतोत इषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुतते नमः। यात इषुः शिवतमा शिवम् बभूवते धनुः। शिवा शरव्या जातवतजानो रुद्रमृडजा। याते रुद्रशिवा तनूरघोरा पापकाशिनी। तया नस्तनुवाशन्तमजा गिरिशन्ताभिचाकशीः। यामिषुम् गिरिशन्तहस्ते बिभर्ष्यस्तवे। शिवाङ्गिरित्रताम् कुरु माहिगुंसेः पुरुषम् जगते। शिवेन वचसा त्वा गिरिशाच्छावदामसि। यथा नः सर्वमिज्जगदजक्ष्मगुम् सुमना असत्। अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिषक्। अहीगश्च सर्वान् जम्भयन् सर्वाश्च जातु धान्यः। असौ यस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः। ये चेमागुम् रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैठागुम् हेड ईमहे। असंयोऽवसर्पति नीलग्रीवो विलोहितः। उतैनम् गोपा अदृशन्नदृशन्नुदहार्यः। उतैनम् विश्वा भूतानि सदृष्टो मृडजातिनः। नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे। अथो ये अस्य सत्।